ॐ कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् अञ्जनानन्दनं वीरं जानकीशोकनाशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः। सुन्दरकाण्डं सर्गं 59। अथ श्रीमद्वाल्मीकिरामायणे सुन्दरकाण्डे 59तमः सर्गः। अनन्तकार्यप्ररोचनम्। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुमुत्तरम्। सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रीणितं मनः। आर्याया सदृशं शीलं सीतायाः प्लवगर्षभाः तपसा धारयेल्लोकान् क्रुद्धा वा निर्दहेदपि। सर्वतातिप्रकृष्टोऽसौ रावणो राक्षसेश्वरः यस्य तां स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती। जनकस्य सुता कुर्यात् यत्क्रोधकलुषीकृता जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाकपीन्। अस्मिन्नेवं गते कार्ये भवतां च निवेदिते न्यायं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ। अहमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलम्। किं पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः कृतास्त्रैः प्लवगैः शक्तैर्भवद्भिर्विजयैषिभिः। अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सह पुत्रं वधिष्यामि सहोदरयुतं युधि। ब्राह्ममस्त्रं च रौद्रं च वायव्यं वारुणं तथा। यदि शक्रजितोऽस्त्राणि दुर्निरीक्ष्याणि संयुगे तान्यहं निहनिष्यामि विधमिष्यामि राक्षसान्। भवतामभ्यनुज्ञातो विक्रमो मे ऋणद्धितं मया तुला विसृष्टा हि शैलवृष्टेर्निरन्तरा। देवानपि रणे हन्यात् किं पुनस्तान् निशाचरान्। भवतामननुज्ञातो विक्रमो मे ऋणद्धि मां सागरोऽप्यतियाद्वेलां मन्दरः प्रचलेदपि। न जाम्बवन्तं समरे कम्पयेदरिवाहिनी सर्वराक्षससङ्घानां राक्षसायेन पूर्वजाः। अलमेकोऽपि नाशाय वीरो वालिसुतः कपिः प्लवगस्योरुवेगेन नीलस्य च महात्मनः। मन्दरोऽप्यवशीर्येत किं पुनर्युधि राक्षसाः। सदेवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारं
शंसतद्विविधस्य वा अश्विपुत्रौ महावेगा वेतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे मयैव निहता लङ्का दग्धा भस्मीकृता पुरी राजमार्गेषु सर्वेषु नाम विश्रावितं मया जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः अहं कोसलराजस्य दासः पवनसम्भवः हनूमान् इति सर्वत्र नाम विश्रावितं मया अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्ताञ्चिंशपामूले साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघरेखा परिवृता चन्द्ररेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितम् पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी अनुरक्ता हि वैदेही रामे सर्वात्मना शुभा अनन्यचित्ता रामेण पौलोमीव पुरन्दरे तदेकवासः संवीता रजोध्वस्ता तथैव च सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदावने एकवेणीधरा दीना भर्तृचिन्तापरायणा अधशय्या विवर्णाङ्गी पद्मिनीव हिमोदये रावणाद्विनिवृद्धार्ता मर्तव्यकृतनिश्चया कथञ्चिन्मृगशाभाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्थं प्रकाशिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं स महात्मा दशाननः निमित्तमात्रं रामस्तु वधे तस्य भविष्यति सा प्रकृत्यैव तन्वङ्गी तद्वियोगा च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुताङ्गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपकल्प्यताम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 59तमः सर्गः। ॐ जानकीकान्तस्मरणं जय जय राम राम।